महांतो गृह्णन्तु विश्वक्सेनं सकल विबुध प्रौढ़ सैन्याधिनादं मुद्रादिक्रे करतलयुगे ददानं मेघश्यामं दुमनिमकुटं पीतवस्त्रं दुवांगं जायेद्देवं विदितुर्जं सूत्रवत्या समेदं यस्य द्विवृतवक्त्राद्या पारिषद्या परस्तदं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये ओम तदेव लग्नं सुदिनं तदेव ताराबलं विद्याबलं दैवबलं तदेव लक्ष्मीपदे ओम भगवतो बलेन भगवतो वीर्येण भगवस्तेजसा भगवतः ब्रह्मोत्सव कर्म करिष्यामि రండి బాజా आद्यस्य नः कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियकुलं प्रणमामि मूर्धना भक्त्यादिगुणार्णवं यतेन्द्रप्रवणं वन्दे रम्यजा मातरं मुनिम् सर्वविजया सहस्रार विराजिता शरणं त्वां प्रपन्नोऽस्मि श्रीकर श्री सुदर्शना गोविंदा नीलातुङ्गस्थलगिरितटे सुत्पमद्भोज्य कृष्णम् पाराद्यं स्वं श्रुतिशतशिरः सिद्धमत्यापयन्ति स्वोत्तिष्ठायां सजनिगलितं या बलात्कृत्य भुङ्क्ते गोदादस्यै नम इदमिदं भूय एवास्तु भूयः सप्तलोके निर्वाहकौरकिटकटाक्षलीलां श्रीरङ्गहर्म्यदलमङ्गलदीपरेखां श्रीरङ्गराजमहिषीं श्रियमात्रयामः वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् विश्वक्सेनन्तमाश्रये समुचीनान्यवेत्परितो वदन्ति विश्वक्सेनान्नयन्ति योऽस्मान् द्वेष्टयन् च वयन् विस्मान् विश्वक्सेनाभिवृषदा हवे तत्पुरुषाय विद्महे वेत्रहस्ताय धीमहि शान्तप्रचोदयात् विश्वक्सेनमावाहयामि भुवः विश्वक्सेनमावाहयामि भुवः विश्वक्सेनमावाहयामि भूर्भुवः स्वः विश्वक्सेनमावाहयामि परिवाराय श्रीमते विश्वक्सेनाय नमः स्वागत प्रतिमा स्थापना अभिमुखे गणमुद्रा प्रदर्श्य हृदयाय नमः ओम इंद्रसे स्वाहा ओम शिखायै ओम कवचाय ओम नेत्राभ्याम हस्त्राय भट विश्वक्सेनमुद्रां प्रदर्श्य परिवाराय श्रीमते विश्वक्सेनाय नमः
अर्घ्यं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः पादयोः पाद्यौ समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः आचमनीयं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः औपचारिकेन स्नानो ॐ नाभोहिष्ठामयो भुवस्तान ऊर्जे दधातनाय चक्षसे योगशिवनभारसस्तस्य भाजयते हनः मातरः तस्मारङ्गमामभोजस्य क्षयाय जन्मथा जनयथा जनः सपरिवाराय श्रीमते विश्वक्सेनाय नमः अनन्तरं शुद्ध आचमनीयं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः अक्षतान् समर्पयामि नाराय श्रीमते विश्वक्सेनाय नमः पुण्ड्रान् धारयामि ॐ नारायणाय विद्महे वासुदेवाय धीमहि विष्णुप्रचोदयात् सपरिवाराय श्रीमते विश्वक्सेनाय नमः वेदार्थमक्षतान् समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् यस्यमग्र्यं प्रतिबिल्यशुद्धं यज्ञोपवीतं बलमस्तु तेजः सपरिवाराय श्रीमते विश्वक्सेनाय नमः श्रीचन्दनं समर्पयामि ॐ गन्धद्वारान्दुराधरजां नित्यपुष्टाङ्गरीषिणी ईश्वरीं सर्वभूतानां दामिह बह्वये श्रियो सपरिवाराय श्रीमते विश्वक्सेनाय नमः चूर्णं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः लेपनं समर्पयामि सपरिवाराय श्रीमते विश्वक्सेनाय नमः पुष्पैः पूजयामि ॐ श्रीमते नमः सूत्रवत्या समेताय नमः ॐ सेनेशाय नमः सर्वपालकाय नमः ॐ शोभनाङ्गाय नमः मणिकुण्डलधराय नमः ॐ दत्तकाञ्चनभूषणाय नमः हरिभद्राय नमः ॐ हरिप्रियाय नमः सर्वशास्त्रार्थतत्त्वज्ञाय नमः ॐ सर्वाभीष्टफलप्रदाय नमः परिवाराय श्रीमते विश्वक्सेनाय नमः नानाविधपरिमलपत्रकुसुमाञ्जलिं समर्पयामि धूपमाघ्रापयामि ऊर्ध्वानन्दिवारतिं पृथिव्या वैश्वानरमृदाय जातमग्न्यो कलिगुं सम्राजपतिभिञ्जलानामासन्नापात्रं जनयन्त देवा साक्षाद्दीपं दर्शयामि दीप्यस्वरातवेदो भग्नल्निर्वृतिं मम पशोभुश्च मह्यमावह जीवनं च दिशो दिशा परिवाराय श्रीमते विश्वक्सेनाय नमः धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि भागशः तत्र आसादित काश्मीरफलोपहारनैवेद्यो समर्पयामि प्रोक्षणिशिच्या शोषणदाहर प्लावनादिभिर्विरोध्य सुरसुरमत्रया मृगीकृत्या ॐ त्रया निवेद्य ॐ देवस्य बाहुभ्यां पुरुषोस्ताभ्यालदे मध्ये मध्ये पानीयं समर्पयामि उत्तराभूषणं समर्पयामि प्रक्षालयामि बालौ प्रक्षालयामि ताम्बूलं समर्पयामि मन्त्रपुष्पदक्षिणां समर्पयामि मतो देवा वल्दुनो यतो विष्णुर्विचक्रमे सूर्या सप्तधामभिः दक्षिणाकं ताम्बूलं समर्पयामि मधुरकलराजनदीपम् ॐ दानो हि गोधीर्जातवेदोगामश्वं बलिधं जगते अभिभ्रदग्धाय श्रिया मां परिपालय गोविन्द अनया ध्यान आवाहनादि षोडशोपचार पूजया आवाहित श्री विश्वक्सेन सुप्रेतस्य प्रसन्ना वरदो भवतु उत्तरेऽधिकर्मण्यविघ्नमस्तुति भवन्तु महान्तो न गृह्णन्तु सर्वकर्मण्यविघ्नमस्तु विश्वक्सेनं यथा स्थानमुद्वासयामि ॐ यज्ञेन यज्ञमयजन्तु देवाः तानि धर्माणि प्रथमान्यासन् देहनागो महिमानः सजन्ते प्रभोर्वेदाध्यासन्ति देवाः शोभनार्थे क्षेमाय पुनरागमनाय च
విశ్వక్సేన ప్రసాదం భగవత్పాదమూలే సమర్ప్య భవతి శివాయ పురుషశ్చరేంద్రియ ఆయుష్యేంద్రియే ప్రతిష్టతే ప్రసాద సిద్ధిరస్తు ఓం భూమిర్భూమ్నేతి భూము సంప్రోక్ష్య ఓం భూమిర్భూమ్నాద్యోర్వరిణాంతరిక్షం మహిత్వా దేవ్యదిగ్నిమల్లాదమల్లాధ్యాయాదధే ధనర్ధరాయేతి భూము సంప్రార్థ్య ఓం ధనుర్ధరాయే విద్మహే సర్వసిద్ధేతి ధీమహి తన్నో ధరా ప్రచోదయాత్ ద్వారేతి గోమయేన నిలిప్య ఓం గంధద్వారాంగురాధరశాన్ నిత్యపుష్టాంగరీషిణీ ఈశ్వరీం సర్వభూతానాం దామిహో బహ్వయే శ్రియా ఆపవల్లందది పంచచూర్ణైరలంకృత్య ఓం ఆపవందంతు దేవసే దీర్ఘాయత్వాయ వర్తసే యస్తారుణాకీరిణామన్యమానో మర్త్యం మర్త్యో జోహవీమి సువాసైరి వస్త్రం నిధాయ ఓం యువాసువాసా పరవీనావాత్సౌ శ్రేయాన్ భవతి జాయమానః బంధేరాధకమయోన్నయంతి స్వాధియో మనసా దేవయంతః గ్రీష్మో హేమంతమంత్రేణ శాలితండులాన్ నిక్షిప్య ఓం గ్రీష్మో హేమంతౌతనో వసంతః శరద్వర్షాస్సు విదన్నోऽస్తు తేషామృతో నాగో శతశారదానాం నివాతయేషామభయే స్యామ